भवते एवं वेद यो बाबायतनं वेद आयतनवान् भवते नक्षत्राणि वा अभावायतनम् आयतनवान् भवते यो नक्षत्राणामायतनं वेद आयतनवान् भवते आभो वै नक्षत्राणामायतनम् आयतनवान् भवते एवं वेद यो वामायतनं वेद आयतनवान् भवते पर्जन्यो वा अवामायतनम् आयतनवान् भवते यः पर्जन्यस्यायतनं वेद आयतनवान् भवते आभो वै पर्जन्यस्यायतनम् आयतनवान् भवते य एवं वेद यो वामायतनं वेद आयतनवान् भवते संवत्सरो वा अवामायतनम् आयतनवान् भवते य संवत्सरस्यायतनं वेद आयतनवान् भवते आभो वै संवत्सरस्यायतनम् आयतनवान् भवते य एवं वेद यो ओप्सुनावं प्रतिष्ठितां वेद प्रत्येवतिष्ठते राजाधिराजाय प्रसह्य सागिने शवनाय गुरुमहे समेङ्गामाङ्गामकामाय मह्यो कामेश्वरो वै शवनो ददातु कुबेराय वै शवनाय महाराजाय नमः वन्दे ऋषभदेवाय चिदवर्णस्वरूपिणे देशसिंहाय तुङ्गाय वेदपादाय नन्दिने नन्दीश्वरस्वामिने नमः वेदपुष्प मंत्रपुष्पांजलिं समर्पयामि ओम हरिः ओम अग्निमे प्रोदितं यज्ञस्य देवमिदं ओरारं रत्नदारवां विषयज्ञोरेत्वा भायवष्ट देवो वश्च विकास्यात्पयतोष्यष्टकमाय कर्मणे अग्नाय धीरये ज्ञानो अभ्यदादये निवादादस्य वरैर्ये सन्नो देवीरभिष्टयावो भवन्तु वेगये संयोरभिष्टबन्धुनः अदा